श्री सिद्ध सरस्वती स्तोत्र। शुक्लां ब्रह्म विचार सार परमा माद्यां जगत व्यापिनीं वीणा पुस्तकधारिणीमभयदां जाढ्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण पासं वीणां मुकुन्द स्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्म विचारसार परमा माद्यां जगत व्यापिनीं वीणा पुस्तकधारिणीमभयदां जाढ्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण पासं वीणां मुकुन्द स्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्म विचारसार परमा माद्यां जगत व्यापिनीं वीणा पुस्तकधारिणीमभयदां जाढ्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण पासं वीणां मुकुन्द स्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता। या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसार परमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण पासं वीणां मुकुन्द स्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसार परमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण पासं वीणां मुकुन्द स्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसार परमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण पासं वीणां मुकुन्द स्फटिकमणिनिभां भासमाना समानां। सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण। पासं वीणां मुकुन्दस्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण। पासं वीणां मुकुन्दस्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां। हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण। पासं वीणां मुकुन्द स्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण। पासं वीणां मुकुन्द स्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण। पासं वीणां मुकुन्द स्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां। वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण। पासं वीणां मुकुन्दस्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण। पासं वीणां मुकुन्दस्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहां। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। दोभिर्युतैश्चतुर्भिः स्फटिकमणि मयीमक्षमालां दधानां हस्तेनेकेन पद्मं सितमपि च सुखं पुस्तकं चापरेण। पासं वीणां मुकुन्दस्फटिकमणिनिभां भासमाना समानां सा मे वादे च तथ्यं निवसतु वदने सर्वदा सुप्रसन्ना। या कुन्देन्दुतुषारहारधवला या सुप्रभस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा।